ॐ श्री आञ्जनेयाष्टोत्तरशतनामावली। ॐ आञ्जनेयाय नमः। ॐ महावीराय नमः। ॐ हनुमते नमः। ॐ मारुतात्माजयाय नमः। ॐ तत्त्वज्ञानप्रदाय नमः। ॐ सीतादेवी मुद्रप्रदायकाय नमः। ॐ अशोकावनिकाचित्रे नमः। ॐ सर्वमायाविभञ्जनाय नमः। ॐ सर्वबन्धविमुक्ताय नमः। ॐ रक्षोविध्वंसकारकाय नमः। ॐ परविद्यापरिहाराय नमः। ॐ परशौर्यविनाशनाय नमः। ॐ परमन्त्रनिराकर्त्रे नमः। ॐ परयन्त्रप्रभेदकाय नमः। ॐ सर्वग्रहविनाशिने नमः। ॐ परविद्यापरिहाराय नमः। ॐ परशौर्यविनाशनाय नमः। ॐ परमन्त्रनिराकर्त्रे नमः। ॐ परयन्त्रप्रभेदकाय नमः। ॐ सर्वग्रहविनाशिने नमः। ॐ भीमसेन सहायकृते नमः। ॐ सर्वदुःखहराय नमः। ॐ सर्वलोकचारिणे नमः। ॐ मनोजवाय नमः। ॐ पारिजातद्रुमूलस्थाय नमः। ॐ सर्वमन्त्रस्वरूपिणे नमः। ॐ सर्वतन्त्रस्वरूपिणे नमः। ॐ सर्वयन्त्रात्मकाय नमः। ॐ कपीश्वराय नमः। ॐ महाकायाय नमः। ॐ सर्वरोगहराय नमः। ॐ प्रभवे नमः। ॐ बलसिद्धिकराय नमः। ॐ सर्वविद्यासम्पत्प्रादकाय नमः। ॐ कपिसेनानायकाय नमः। ॐ भविष्यच्चतुरानायनाय नमः। ॐ कुमार ब्रह्मचारिणे नमः। ॐ रत्नकुण्डलदीप्तिमते नमः। ॐ चञ्चलद्वालसन्नद्धलम्बमानशिखोज्ज्वलाय नमः। ॐ गन्धर्वविद्यतत्त्वज्ञाय नमः। ॐ महाबलपराक्रमाय नमः। ॐ कारागृहविमुक्त्रे नमः। ॐ शृङ्खलाबन्धविमोचकाय नमः। ॐ सागरोत्तारकाय नमः। ॐ प्राज्ञाय नमः। ॐ रामदूताय नमः। ॐ प्रतापवते नमः। ॐ वानराय नमः। ॐ केसरीसुताय नमः। ॐ सीताशोकनिवारकाय नमः। ॐ अञ्जनागर्भसम्भूताय नमः। ॐ बालार्कसदृशानाय नमः। ॐ विभूषणप्रियकराय नमः। ॐ दशग्रीवकुलान्तकाय नमः। ॐ लक्ष्मणप्राणदात्रे नमः। ॐ वज्रकायाय नमः। ॐ महाद्युतये नमः। ॐ चिरञ्जीविने नमः। ॐ रामभक्ताय नमः। ॐ दैत्यकार्यविघातकाय नमः। ॐ अक्षहन्त्रे नमः। ॐ काञ्चनाभाय नमः। ॐ पञ्चव्रताय नमः। ॐ महातपसे नमः। ॐ लङ्किनीभञ्जनाय नमः। ॐ श्रीमते नमः। ॐ सिंहिका प्राणभयञ्जनाय नमः। ॐ गन्धमादनशैलस्थाय नमः। ॐ लङ्कापुरविदाहकाय नमः। ॐ सुग्रीवसचिवाय नमः। ॐ धीराय नमः। ॐ शूराय नमः। ॐ दैत्यकुलन्तकाय नमः। ॐ सुरार्चिताय नमः। ॐ महातेजसे नमः। ॐ रामचूडामणिप्रदाय नमः। ॐ कामरूपिणे नमः। ॐ पिङ्गलाक्षाय नमः। ॐ वातिमैनाकपूजिताय नमः। ॐ कबलीकृतमार्ताण्डमण्डलाय नमः। ॐ विजितेन्द्रियाय नमः। ॐ रामसुग्रीववसन्दत्रे नमः। ॐ मैरावणमर्दनाय नमः। ॐ स्फटिकाभाय नमः। ॐ वागदीशाय नमः। ॐ नव्याकृतपिण्डिताय नमः। ॐ चतुर्भाववे नमः। ॐ दीनबन्धवे नमः। ॐ महात्मने नमः। ॐ भक्तवत्सलाय नमः। ॐ सञ्जीवननगाहर्त्रे नमः। ॐ शुचये नमः। ॐ वाग्मिने नमः। ॐ दृढवताय नमः। ॐ कालनेमि प्रमत्तानाय नमः। ॐ हरिमर्कटमर्कटाय नमः। ॐ दान्ताय नमः। ॐ शान्ताय नमः। ॐ प्रसन्नात्मने नमः। ॐ शतकण्ठमदाप्रौत्रे नमः। ॐ योगिने नमः। ॐ रामकथालोलाय नमः। ॐ सीतान्वेषणपण्डिताय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनकाय नमः। ॐ रुद्रवीर्यसमुद्भवाय नमः। ॐ इन्द्रजित्प्रहितमुग ब्रह्मास्त्रविनावारकाय नमः। ॐ पार्थध्वजग्रसंवासिने नमः। ॐ शरपञ्जरभेदकाय नमः। ॐ दशभाववे नमः। ॐ लोकपूज्याय नमः। ॐ जाम्बवत्प्रीतिवर्धनाय नमः। ॐ सीता समेत श्रीरामपादासेवधुरन्धराय नमः।